हरि ओं श्री गुरुभ्यो नमः। श्री सीतालक्ष्मण भरत शत्रुघ्न समेत श्रीरामचंद्र स्वामिने नमो नमः। श्रीमद् वाल्मीकि रामायणं सुंदरकांडं षड्विंश सर्ग आत्महत्या निश्चयः। प्रसक्ताश्रुमुखीत्येवं ब्रुवन्ती जनकात्मजा अधो मुखमुखी बाला विलप्तुम् उवत्सगमे उन्मत्तेव प्रमत्तेव भ्रान्तचित्तेव शोचति उपवृत्ता किशोरी वा विवेष्टन्ती महीतले राघवस्य प्रमत्तस्य राक्षसा कामरूपिणा रावणेन प्रपत्याहं मानीता क्रोशती बलाद् राक्षसी वशमापन्ना भस्यमाना सुदारुणं चिन्तयन्ती सुदुःखार्ता नाहं जीवितुमुत्सहे न हि मे जीवितैरर्थो नैवार्थे न च भूषणैः वसन्त्या राक्षसी मध्ये विना रामं महारथम् अस्मसारमिदं नूनम् अथवाप्यजरामरं हृदयं मम येनेदं न दुःखेनावशीर्यते धिङ्माम् अनारां सतीं याहं तेन विना कृता मुहूर्तमपि रक्षामि जीवितं पापजीविता का च मे जीविते श्रद्धा सुखे वा तं प्रियं विना भर्तारं सागरान्तायाः वसुधाया प्रियं व्रतं विद्यतां भक्ष्यतां वापि शरीरं विसृजाम्यहम् न चाप्यहं चिरं दुःखं सह्यं प्रियवर्जिता चरणेनाभिसव्येन न स्पृशेयं निशाचरं रावणं किं पुनरहं कामयेयं विगर्हितं प्रत्याख्यातं न जानाति नात्मानम् आत्मनः यो नृशंसस्वभावेन मां प्रार्थयितुमिच्छति छिन्नाभिन्ना विभक्ता वा दीप्ते वाग्नौ प्रदीपिता रावणं नोपतिष्ठेयं किं प्रलापेन वश्चिरम् ख्याता प्राज्ञा कृतज्ञश्च सानुक्रोशश्च राघवः सद्वृत्तो निरनुक्रोशः सङ्गे मद्भाग्यसंशयात् राक्षसानं सहस्राणि जनस्थाने चतुर्दश येनैकेन निरस्तानि समं किं नाभिपद्यते निरुद्धा रावणेनाहम् अल्पवीर्येण राक्षसा समर्थ खलु मे भर्ता रावणं हन्तुमाहवे विराधो दण्डकारिण्ये येन राक्षसपुङ्गवः रणे रामेण निहतः समं किं नाभिपद्यते कामं मध्ये समुद्रस्य लङ्घेयं दुष्प्रदर्शना न तु राघवबाणानां गतिरोधो भविष्यति किं नु तत्कारणं येन रामो दृढपराक्रमः राक्षसापहृतं भार्यम् इष्टां नाभ्यपद्यते इहस्तां मां न जानीते सङ्गे लक्ष्मणपूर्वजः जानन्नपि हि तेजस्वी दर्शनं मर्शयिष्यति हृदेरि यो अभिगत्वा मां राघवाय निवेदयेत् गृध्रराजोऽपि सरणे रावणेन निपातितः कृतं कर्म महत्तेन मां तथाभ्य अवपद्यताम् तिष्ठता रावणद्वन्द्वे वृद्धेनाभिचडायुषा यदि मामिह जानीयाद् वर्तमानं स राघवः अद्य बाणैरविक्रुद्धः कुर्यालोक अराक्षसं विधमेच्छ पुरीं लङ्कां शोषयेच्छ महोदधिं रावणस्य च नीचस्य कीर्तिं नाम च नाशयेत् ततो निहतनाथानां राक्षसीनां गृहे गृहे यदाहमेवं रुदति तथा भूयो न संशयः अन्विष्य राक्षसां लङ्कां कुर्याद्रामा स लक्ष्मणः न हि ताभ्यां रिपुर्दृष्टो मुहूर्तमभिजीवति चिदाधु
धूमाकुलपथां गृध्रमण्डलसङ्कुला अचिरेणैव लङ्घेयं श्मशानसदृशी भवेत् अचिरेणैव कालेन प्राप्स्याम्येव मनोरथं दुष्प्रस्थानोऽयमाख्यादि सर्वेषां वो विपर्ययम् यादृशानीह दृश्यन्ते लङ्कायामशुभानि वै अचिरेणैव कालेन भविष्यति हतप्रभा नूनं लङ्काहते पापे रावणे राक्षसाधमे शोषं यासरि दुर्धर्षा प्रमदा विधवा यथा पुण्योत्सवसमृद्धा च नष्टभर्त्रे स राक्षसा भविष्यति पुरी लङ्का नष्टभर्त्रे यथङ्गना नूनं राक्षसकन्यानां रुदन्तीनां गृहे गृहे श्रोष्यामि न चिरादेव दुःखार्थानामिह धन्विनी दुःखार्थानामिह ध्वनिम् सान्धकारा हतद्योधा हतराक्षसपुङ्गवा भविष्यति पुरी लङ्का निर्दग्धा रामसायकैः यदि नाम सशूरो मां रामो रक्तान्दलोचनः जानीयाद्वर्तमानं हि रावणस्य निवेशने अनेन तु स्नुंसेनां रावणेनाथमेन मे समयो यस्तु निर्दिष्टः तस्य कालोऽयमागतः अकार्यं येन जानन्ति नैहृदा पापसारिणः अधर्मात्तु महोत्पादो भविष्यति हि साम्प्रतं नैते धर्मं विजानन्ति राक्षसापि शिदाशनाः ध्रुवं मा प्रातराशार्थे राक्षसा कल्पयिष्यति साहं कथं करिष्यामि तं विना प्रियदर्शनं रामं दट्टान्तनयनम् अवश्यन्ती सुदुःखिता यदि कश्चित् प्रदादा मे विशस्याद्य भवेदिहां क्षिप्रं वैवस्वतं देवं पश्येयं परिणा विना नानाजाना जीवितं ब्राह्मः समां भरतपूर्वजः जानन्दो तौ न कुर्यादां नोर्व्यां हि मम मार्गणं नूनं ममैव शोकेन स वीरो लक्ष्मणाग्रजः देवलोकमिदो यादः त्यक्त्वा देहं महीतले धन्या देवास गन्धर्वाः सिद्धाश्च परमर्षयाः मम पश्यन्ति ये नाथं रामं राजीवलोचनम् अथवा न हि तस्यार्थो धर्मकामस्य धीमतः मया रामस्य राजर्षेर्भार्यया परमात्मनः दृश्यमाने भवेत् प्रीतिः सौहृदं नास्य पश्यतः नाशयन्ति कृतघ्नानास्तु न रामो नाशयिष्यति किं नु मे न गुणा केचित् किं वा भाग्यक्षयो हि मे याहं सीदामि रामेण हीना मुख्येन भामिनी श्रेयो मे जीवितात्मर्थं विहीनाया महात्मनः रामादक्लिष्टचारित्रात् शूरा शत्रुनिबर्हणात् अथवा निस्तशस्त्रौ च वने मूलफलासिनो भ्रातरो हि नरश्रेष्ठो चरन्दो वनगोचरो अथवा राक्षसेन्द्रेण रावणेन दुरात्मना छद्मना घातितो शूरो भ्रातरो रामलक्ष्मणो साहमेवं गते काले मर्तुमिच्छामि सर्वथा न च मे विहितो मृत्युः अस्मिन् दुःखे विवर्तते धन्या खलु महात्मानो मुनया सत्यसम्मदाः जीतात्मानो महाभागा येषां नस्तप्रिया प्रिये प्रियन्न सम्भवेत् दुःखम् अप्रियादधिकं भयं ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मनां साहं त्यक्ता प्रियेणेह रामेण विदितात्मना प्राणां त्यक्ष्यामि पापस्य
रावणस्य गदावशम्। इति श्रीमद् रामायणे सुन्दरकाण्डे षड्विंशः सर्गः। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। सर्वं श्रीकृष्णार्पणमस्तु।